श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं लब्धदेहायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 3 अध्यायं 6 श्रीदेवी निजरूप उपदेशम्। ओं नमः चण्डिकायै। ब्रह्मोवाच इति पृष्टा मया देवी विनया वनतेन च उवाच वचनं श्लक्ष्ण आद्या भगवती सा देव्युवाच सदैकत्वं न भेदोऽस्ति सर्वदैव ममास्य च योऽसौ साहमहं योऽसौ भेदोऽस्ति मतिविप्रमात् आवयोरन्तरं सूक्ष्मं यो वेदमतिमान् हि सः विमुक्तः स तु संसारान् मुच्यते नात्र संशयः एकमेवाद्वितीयं वै ब्रह्म नित्यं सनातनं द्वैतभावं पुनर्याति काल उत्पित्सु सम्यके। यथा द्वीपस्ततोपादेः योगात् सञ्जायते द्विधा छायेवादर्शमध्ये वा प्रतिबिम्बं तथा वयोः भेद उत्पत्तिकाले वै सर्गार्थं प्रपद्यज दृश्यादृश्यविभेदोऽयं त्वयि विद्ये सति सर्वथा नाहं स्त्री न पुमांश्चाहं न क्लीपं सर्गसङ्क्षये सर्गे सति विभेदः स्यात् कल्पितोऽयं धिया पुनः अहं बुद्धिरहं श्रीश्च धृतिकीर्तिस्मृतिस्तथा श्रद्धा मेधा दया लज्जा क्षुधा तृष्णा तथा क्षमा कान्तिशान्तिपिपासा च किं नाहं पश्य संसारे मद्वियुक्तं किमस्ति हि सर्वमेवाहमित्येवं निश्चयं विद्धि पद्मज एतैर्मे निश्चितैर्रूपैः विहीनं किं वदस्व मे तस्मादहं विदे चास्मिन् सर्गे वै वितता भवं नूनं सर्वेषु देवेषु नानानामदराह्यहं भवामि शक्तिरूपेण करोमि च पराक्रमं गौरी ब्राह्मी तथा रौद्री वाराहि वैष्णवी शिवा वारुणी चादगौ बेरी नारसिंही च वासवी उत्पन्नेषु समस्तेषु कार्येषु प्रविशामि तान् करोमि सर्वकार्याणि निमित्तं तं विधाय वै जले शीतं तथा वह्ना वैष्णव्यं ज्यो मया त्यक्तं विदेनूनं स्पन्दितुं न क्षमं भवेत् जीवजातं च संसारे निश्योऽयं ब्रुवे त्वयि अशक्तः शङ्करो हन्तुं दैत्यान् किल मयोज्जितः शक्तिहूनं नरं रुभ्रूते लोकश्चैवातिदुर्बलं रुद्रहीनं विष्णुहीनं न वदन्ति जना किल शक्तिहीनं यथा सर्वे प्रवदन्ति नराधमं पतितस्खलितो भीतः शान्तः सद्रुवशं गतः अशक्त प्रोच्यते लोके नारुद्र कोऽपि कथ्यते तद्विद्धि कारणं शक्तिः यथा त्वं च शुश्रूषक्षसि भविता च यथा युक्तः शक्त्या कर्ता धरा स्थिरा तदा धर्तुं शक्तियुक्ता यदा भवेत् अन्यथा चेदशक्ता स्यात् परमाणोश्च धारणे तथा शेषत् तथा कूर्मो येऽन्ये सर्वे च दिग्गजाः मत्युक्ता वै समर्थाश्च स्वानि कार्याणि साधितुं जलं पिबामि सकलं संहरामि विभावशं भवनं स्तम्भयामि यदिच्छामि तथाचरं तत्त्वानां चैव सर्वेषां कदापि कमलोद्भव असतां भावसन्देहः कर्तव्यो न कदाचन कदाचित् प्रागभावः स्यात् प्रध्वं स भाव एव वा मृत्
शाश्वतं क्षणिकं शून्यं नित्यानित्यं सकर्तृकम् अहङ्कारग्रमिञ्चैव सप्तभेदै विवक्षितं गृहाणाजमहत्तत्त्वम् अहङ्कारस्तदुद्भवः ततः सर्वाणि भूतानि रचयस्व यथा पुरा व्रजन्तु स्वानि तीक्ष्ण्यानि विरच्य निवसन्तु वः स्वानि स्वानि च कार्याणि कुर्वन्तु दैवभाविताः ग्रहाणे मां द्विदेशक्तिं सुरूपां चारुहासिनीं महासरस्वतीं नाम्ना रजोगुणयुतां वरां श्वेताम्बरधरां दिव्यां दिव्यभूषणभूषितां वरासनसमारूढां ग्रीपार्थं सहचारिणीम् एषा सहचरी नित्यं भविष्यति वराङ्गनामावमं स्था विभूतिं मे मत्वा पूज्यतमां प्रियाम् गच्छत्वन्मनया सार्धं सत्यलोकं बथाशु वै बीजाच्चतुर्विधं सर्वं समुत्पट्य सम्प्रतं लिङ्गकोशाच्च जीवस्तैः सहिता कर्मभिस्तथा वर्धन्ते संस्थिता काले तान् कुरु त्वं यथा पुरा कालकर्मस्य भावाख्यैः कारणैः सकलं जगत् स्वभावस्य गुणैर्युक्तं भूपूर्ववत्स सराचरं माननीय त्वया विष्णुः पूजनीयश्च सर्वदा सत्त्वगुणप्रधानत्वात् अधिकत् सर्वतः सदा यदा यदा हि कार्यं वो भविष्यति दुरत्ययं करिष्यति पृथिव्यां वै अवतारं तदा हरिः भवोऽयं ते सहायश्च भविष्यति महाबलः समुत्पाद्य सुरान् सर्वान् विहरस्व यथा सुखं ब्राह्मणा क्षत्रिया वैश्या नानायज्ञैः सदक्षिणैः यजिष्यन्ति विधानेन सर्वान् वस्तु समाहिताः मन्नामोच्चारणात् सर्वे मकेषु सकलेषु च सदा तृप्ताश्च सन्तुष्टा भविष्यत्वं सुरा किल शिवश्च माननीयो वै सर्वथा यत्तमो गुणाः यज्ञकार्येषु सर्वेषु पूजनीयप्रयत्नतः यदा पुनः सुराणां वै भयं दैत्यात् भविष्यति शक्तयो मे तदोत्पन्ना हरिष्यन्ति सुविग्रहाः वाराहि वै नवाक्षरमिदं मन्त्रं बीजध्यानयुतं सदा जपन् सर्वाणि कार्याणि कुरु त्वं कमलोद्भव मन्त्राणामुत्तमोऽयं वै त्वं जानीहि महामते हृदये ते सदा धार्यः सर्वकामार्थसिद्धये इत्युक्त्वा मां जगन्माता हरिं प्राह शुचिस्मिता विष्णो व्रजग्रहाणे मां महालक्ष्मीं मनोहरां सदा वक्षस्थले स्थाने भविता नात्र संशयः क्रीडार्थं ते मया दत्ता शक्ति सर्वार्यदा शिवा त्वयेयं नावमन्तव्या माननीया च सर्वदा लक्ष्मीनारायणाख्योऽयं योगो वै विहितो मया जीवनार्थं कृता यज्ञा देवानां त्वं च वेदा शिवस्त्वेते देवा मद्गुणसम्भवाः मान्या पूज्याश्च सर्वेषां भविष्यन्ति न संशयः ये विभेदं करिष्यामि मानवा मूढचेतसः निरयं ते गमिष्यन्ति विभेदान्नात्र संशयः यो हरिः स शिवः साक्षाद्यः शिवः स स्वयं हरिः एतयोर्भेदमातिष्ठन् नरकाय भवेन्नरः तथैव द्रहिणो ज्ञेयो नात्र कार्या विचारणा अपरो गुणभेदोऽस्ति शृणु विष्णो ब्रवीमि ते मुख्यसत्त्वगुणस्तेस्तु परमात्मविचिन्तने गौणद्वेऽपि परौ ज्ञातौ रजोगुणतमो गुणौ लक्ष्म्यां सह वाग्बीजं कामराजं च मायाबीजं तृतीयकं मन्त्रोऽयं त्वं रमाकान्त मद्दत्त परमार्थदः गृहीत्वा जपतं नित्यं विहरस्व सदा सुखं न ते मृत्युभयं विष्णो न कालप्रभवं भयं न यावदेश विहारो मे भविष्यति सुनिश्चयः संहरिष्याम्यहं सर्वं यदा विश्वं चराचरं भवन्तोऽपि
तदा नूनं मयि लीना भविष्यत् स्मर्तो व्योऽयं सदा मन्त्रः कामदो मोक्षतस्तथा उद्गीतेन च संयुक्तः कर्तव्यशुभमिच्छता कारयित्वादवैकुण्ठं वस्तव्यं पुरुषोत्तम निर्गुणाशङ्करं देवमवोचदमृतं वचः देव्युवाच गृहाणहर गौरीं त्वं महाकालीं मनोहरां कैलासं कारयित्वा च विहरस्व यथाशुकं मुख्यस्तमो गुणस्तेस्तु गौण्यौ सत्त्वरजो गुणौ विहरासुरनाशार्थं रजो गुणतमो गुणौ तपस्तप्तं तदा कर्तुं स्मरणं परमात्मनः सर्वसत्त्वगुणशान्तो गृहीतस्व सता नगः सर्वथा त्रिगुणाभ्यूयं सृष्टिस्थित्यन्तकारकाः येभिर्विहीनं संसारे वस्तु नैवत्र कुत्रचित् वस्तुमात्रं तु यद्दृश्यं संसारे त्रिगुणं हि तत् सगुणा निर्गुणा चाहं समये शङ्करोत्तमा सदाहं कारणं शम्भो न च कार्यं कदाचन सगुणा कारणत्वाद्वै निर्गुणा पुरुषान्तिके महत्तत्त्वमहङ्कारो गुणाशब्दादयस्तथा कार्यकारणरूपेण संसरन्ते दिवहर्निशं सदुद्भूतस्त्वहङ्कारः तेनाहं कारणं शिवा अहङ्कारश्च मे कार्यं त्रिगुणोऽसौ प्रतिष्ठितः अहङ्कारान् महत्तत्त्वं बुद्धिः सा परिकीर्तिता महत्तत्त्वं हि कार्यं स्यादहङ्कारो हि कारणं तन्मात्राणि अहङ्कारादुत्पद्यन्ते सदैव हि कारणं पञ्चभूतानां तानि सर्वसमुद्भवे महाभूतानि पञ्चैव मनः षोडशमेव च कार्यं च कारणं चैव गणोऽयं षोडशात्मकः परमात्मा पुमानात्माद्यो न कार्यं न च कारणम् एवं समुद्भव शम्भो सर्वेषामादिसम्भवे संक्षेपेण मया प्रोक्तः तव तत्र समुद्भवः व्रजन्द्वय त्वद्य विमानेन कार्यार्थं मम सत्तमाः स्मरणात् दर्शनं तुभ्यं दास्येऽहं विषमे स्थिते स्मर्तव्याहं सदा देव परमात्मा सनातनः उभयो स्मरणादेव कार्यसिद्धिरसंशयं ब्रह्मोवाच इत्युक्त्वा विससर्जास्मान् तत्त्वा शक्तिषु संस्कृताः विष्णवेत महालक्ष्मी महाकालीं शिवाय च स्वाहा सरस्वतीं मह्यं स्थानात् तस्मात् विसर्जिताः स्थलान्तरं समासाद्य ते जाता पुरुषा वयं चिन्तयन्तः स्वरूपं तत् प्रभावं परमाद्भुतं विमानं तत्समासाद्य संरूढा तत्र वै त्रयः न द्वीपोऽसौ न सा देवी सुधा सिन्धुस्तथैव च पुनर्दृष्टं विमानं वै तत्रास्माभिर्न चान्यथा आसाद्य तस्मिन् विदते विमाने प्राप्ता वयं पङ्कजसन्निधौ च महार्णवे यत्र हतौ दुरत्ययौ मुरारिणा तौ मधुकैटवाक्यौ इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्र्यां संहितायां तृतीयस्कन्धे ब्रह्मणे श्रीदेव्या उपदेशवर्णनं नाम षष्ठोऽध्यायः। ओं श्रीजगदम्बार्पणमस्तु।